नमः शिवाय। ओम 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 नमः शिवाय। वक्रतुंड महाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करः प्रभृतभिः वै सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्मविचारसार परमां आद्यां जगद्व्यापिनीं अवीणापुस्तकधारिणीं अभयदां जाड्यान्धकारापहां। हस्ते स्फाटिकमालिकां च दधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु रूपं देहि जयं देहि यशो देहि द्विषो देहि। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीरविजयो भूतिर्ध्रुवा नीतिर्मतिर्ममो। ॐ हिरण्यवर्णां सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावह तां महावह जातवेदो लक्ष्मीमनपगां मणिं यस्यां हिरण्यं वेन्देहम् मश्वं पुरुषानहम् अश्वपूर्वं रथं मध्यां हस्तिनाद प्रमोदनीं श्रियं देवी मुपहवये श्रीरमां देवीरं काङ्क्षोस्मितां हिरण्यप्राकारा मार्गाञ्ज्वलन्तीं तृप्तां पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा अलक्ष्मीरमेणस्य तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोरविल्वः फलानि तपसानुदन्तो या अन्तरायाश्च बाह्या अलक्ष्मीरुपैतु मां देव कीर्तेश्च मनिना सह प्रादुर्भूतो स्मिरास्त्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षोत्पिपाशा मलां ज्येष्ठाम् अलक्ष्मीं म्यहम् अभूतिम
समृद्धिं च शर्वाङ्निरनुदम् गृहात् गन्धद्वारां दुरादर्शाम् नित्यपुष्टां करेशनिमेश्वरीं सर्वभूतानां तामिहोपहवै श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पुनां रूपमन्नस्य मयि श्रीहितां यशः कर्दमे न प्रजाभूता मयि भवकर्दमा श्रियं वाशय मे कुले मातरं पद्ममालनीम् आपः सृजन् तुष्णिग्नानि चेक्कलि तव शमे गृहे नीच देवीं मातरं श्रियं वाशय मे कुले आर्द्रां पोषकरणीं पुष्टिं पिङ्गलां पद्ममालनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवहत् आर्द्रां यः करणीं यष्टिं सुवर्णां हेमं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो तमा आवह जातवेदो लक्ष्मी मनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो श्वान्विन्देहं नहं यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं सूक्तं पञ्चदशार्थं च श्रीकामः सततं जपेत् हरि ओम सहस्रशीर्षा पुरुष सहस्राक्षः सहस्रपात्र भूमिग्वं सर्वतः स्पृष्ट्वा ततिष्ठदशाङ्गुलं पुरुष सर्वं यद्भूतं यच्च भावयम् उत मृतत्वशेषानो यदन्ये नातिरोहति एतावानस्य महिमातो जयांश्च पुरुषः पादोष्य विश्वभूतानि त्रिपादस्यामृतं दिवि उदयत् पुरुषः पादोऽस्येह भवत् पुनः ततो विश्वङ्गव्यक्रा मत्साशनानसने अभिततो विराट जायत विराजो अधिपुरुषः स अत्यरिच्यत पश्चात् भूमिर्मथो पुरः तस्मात् यज्ञात् सर्वभूत समृतं पृषदाजयं पशु तां चक्रे वायव्यानार ग्राम्याश्च ये तस्मात् यज्ञात् चहशामानि जगिरे छन्दा वंशे जगिरे तस्मात् यजो तजायत तस्मात् दश्वा अजायन्त ये के चोभयादथ गावो तस्मात् जाता अजावयः तं यज्ञं वर्हसि प्रोक्षण पुरुषं जातमग्नतः तेन देव
अयजन्त शाद्या ऋषयश्च ते यत पुरुषं व्यतदो कतिदा व्यकल्पयन्मुखं किमस्यासि किं बाहो किमुरु पादावोच्यते ब्रह्मणो श्यमुखमाशे बाहो राजन्यकृता उरु तदस्य यदवश्य शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुर्यो अजायत श्रोत्रार्द्वायुश्च प्राणाश्च मुखादग्निरजायत नाभ्या आशीदन्तरिक्षध्वं श्रेष्णो द्योषमवर्तत पद्भ्यां भूमि दृशः श्रोत्रार्तथा लोकान् अकल्पयन् यत पुरुषेण हविषा देवायज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्म एद्मः शरद्भवि तस्याशनपरिधयस्त्रि सप्तः समिधः कृता देवा यदज्ञं तन्वाना अवज्ञनपुरुषं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथम न्यासनो हनाकं महिमानो सचन्त यत्र पूर्वे साध्या हसन्ति देवा ॐ ब्राह्मण ब्रह्मणो ब्रह्मवर्चसि जायतं महाराष्ट्रे राजन्यः शूरशब्योति व्याधि महारथो जायतं दोग्ध्रिधेनोर्वोढ शक्ति पुरन्दिरयोषा जिष्णुरथिष्ठा सवेयो युवास्य यजमानस्य वीरो जायतां निकामेनः परजन्यो वर्षतो फलवत्यो न ओषधयः पच्यन्ताम् योगक्षेमो न कल्पताम् मंत्रार्थाः सिद्धयः सन्तो पूर्णाः सन्तो मनोरथाः शत्रूणां बुद्धिनाशोऽस्तु मित्राणामुदयस्तवः ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः शान्तिः शान्तिः। अभी जो आप पढ़ रही थी